ॐ नमो भगवते वासुदेवाय। चतुर्थस्कन्धः एकोनत्रिंशोऽध्यायः। प्रभुनन्दकुमारो मे स्वामिनी वृषभानुजा। कृतार्थोऽहं कृतार्थोऽहं न संशयः। प्राचीनबर्हिरुवाच भगवस्ते वचोऽस्माभिर्न सम्यगवगम्यते कवयस्तद्विजानन्ति न वयं कर्म मोहिताः। नारद उवाच पुरुषं पुरञ्जनं विद्याद्यद्य नक्त्यात्मनः पुरम् एकद्वित्रिचतुष्पादं बहुपादमपादकं यो विज्ञाता हृतस्तस्य पुरुषस्य सखेश्वरः। यन्न विज्ञायते पुंभिर्नामभिर्वा क्रियागुणैः। यदा जिगृच्छन् पुरुषः कात्स्येन प्रकृतिर्गुणान् नवद्वारं द्विहस्ताङ्घ्रि तत्रामनुतसाध्विति। बुद्धिं तु प्रमदां विद्यान् ममाहमिति यत्कृतं यामधिष्ठाय देहिस्मिन् पुमान् भुङ्क्तेच्छविर्गुणान्। सखाय इन्द्रियगणा ज्ञानं कर्म च यत्कृतं सख्यस्तद्वृत्तयः प्राणः पञ्चवृत्तिर्यथोरगः। बृहद्बलं मनोविद्याद् उभयेन्द्रियनायकं पञ्चालः पञ्चविषया यन्मध्ये नवखं पुरम्। अक्षिणीनासिके कर्णौ मुखं शिश्नगुदाविति द्वे द्वे द्वारौ बहिर्याति यस्तदिन्द्रियसंयुतः। अक्षिणीनासिके आस्य मिति पञ्चपुरः कृतः। दक्षिणः कर्ण उत्तराचोत्तरः स्मृतः। पश्चिमे इत्यधो द्वारौ गुदं शिश्नमिहोच्यते खद्योताभिर्मुखी चात्र नेत्रे एकत्र निर्मिते। रूपं बिभ्राजितं ताभ्यां विचष्टे चक्षुषेश्वरः। नलिनी नालिनी नासे गन्धः सौरभ उच्यते। घ्राणोऽवधूतो मुख्यास्यं विपणो वाग्रसद्विदृशः। आपणो व्यवहारोऽत्र चित्रमन्धो बहूदनं। पितृहुर्दक्षिणः कर्ण उत्तरो देवहु स्मृतः। प्रवृत्तं च निवृत्तं च शास्त्रं पञ्चालसंगितं। त्रयानं देवयानं श्रोत्राच्युतधराद्व्रजेत्। आसुरी मेढ्रमर्वाग्द्वार व्यवायो ग्रामीणामृतिः। उपस्थो दुर्मदः प्रोक्तो निर्यतिर्गुद उच्यते। वैशसं नरकं पायुर्लुब्धकोन्धौ तु मे शृणु। हस्तपादौ पुमास्ताभ्यां युक्तो याति करोति च। अन्तःपुरं च हृदयं विशुचिर्मन उच्यते। तत्र मोहं प्रसादं वा हर्ष प्राप्नोति तद्गुणैः। यथा यथा विक्रियते गुणाक्तो विकरोति वा तथा तथोपद्रष्टात्मा तद्वृत्तिरनुकार्यते। देहो रथंस्त्विन्द्रियास्व संवत्सररयो गतिः। द्विकर्मचक्रस्त्रिगुणध्वजः पञ्चासु बन्धुरः। मनोरश्मिर्बुद्धिसूतो
ह्यन्नीडो द्वन्द्वकूवरः पञ्चेन्द्रियार्थप्रक्षेपः सप्तधातुवरूथकः आकूतिर्विक्रमो वाव्यो मृगतृष्णां प्रधावति एकादशेन्द्रियचमुः पञ्चसूना विनोदकृत् संवत्सरश्चण्डवेगः कालो येनोपलक्षितः तस्याहानिह गन्धर्वा गन्धर्व्यो रात्रयः स्मृतः हरन्त्यायुः परिक्रान्त्या षष्ठ्युत्तरशतत्रयम् कालकन्या जरा साक्षाल् लोकस्तां नाभिनन्दति स्वसारं जग्रहे मृत्युः क्षयाय यवनेश्वरः आधयो व्याधयस्तस्य सैनिका यवनाश्चरः भूतोपसर्गासुरयः प्रज्वारो द्विविधो ज्वरः एवं बहुविधैर्दुःखैर्देवभूतात्मसम्भवैः क्लिश्यमानः शतं वर्षं देहे देहि तमोव्रतः प्राणेन्द्रियमनोधर्मान् आत्मन्यध्यस्य निर्गुणः शेते कामलवान् ध्यायन् ममाहम् इति कर्मकृत् यदात्मानमविज्ञाय भगवन्तं परं गुरुं पुरुषस्तु विसज्जेत गुणेषु प्रकृतेः स्वदृक् गुणाभिमानी स तदा कर्माणि कुरुते वशः शुक्लं कृष्णं लोहितं वा यथा कर्माभिजायते शुक्लात् प्रकाशभूयिष्ठान् लोकानाप्नोति कर्हि चेत् दुःखोदरकान् क्रियायासांस्तमः शोकोत्कटान् क्वचेत् क्वचित् पुमान् क्वचिच्च स्त्री क्वचित् नो भयमन्धदिः देवो मनुष्यतिर्यग्वा यथा कर्म गुणं भवः क्षुत्परीतो यथा दीनः सारमेयो ग्रहं ग्रहं चरन् विन्दन्ति यद्दिष्टं दण्डमोदनमेव वा तथा कामाशयो जीव उच्चावच पथा भ्रमन् उपर्यधो वा मध्ये वा याति दिष्टं प्रिया प्रियम् दुःखे स्वेकतरेणापि दैवभूतात्महेतुषु जीवस्य न व्यवच्छेदः स्याच्चेत् तत्प्रतिक्रिया यथा हि पुरुषो भारं शिरसा गुरुमुद्वहन् तं स्कन्धेन स आधत्ते तथा सर्वाः प्रतिक्रियाः नैकान्ततः प्रतीकारः कर्मणां कर्म केवलं द्वयं ह्यविद्योपसृतं स्वप्ने स्वप्न इवानघ अर्थे यविद्यमानेऽपि संसृतिर्न निवर्तते मनसालिङ्गरूपेण स्वप्ने विचरतो यथा अथात्मनोऽर्थभूतस्य यतो नर्थपरम्परा संसृतिस्तद्व्यवच्छेदो भक्त्या परमया गुरौ वासुदेवे भगवती भक्तियोगः समाहितः सदृचीनेन वैराग्यं ज्ञानं च जनयिष्यति सोचिरादेव राजर्षे स्यादच्युतकथाश्रयः शृण्वतः श्रद्दधानस्य नित्यदा स्यादधीयतः
यत्र भागवता राजन् साधवो विशदाशयः भगवद्गुणानुकथन श्रवणव्यग्रचेतसः तस्मिन् महन्मुखरिता मधुभिश्चरित्र पीयूषशेषसरितः परितः स्रवन्ति ताये पिबन्त्यवृत्रसो नृपगाढकर्णैस्तान्न स्पृशन्त्यसनत्रड्भयशोकमोहाः एतैरुपद्रुतो नित्यं जीवलोकः स्वभावजहि न करोति हरेर्नूनं कथामृतनिधौ रतिं प्रजापतिपतिः साक्षात् भगवान् गिरिशो मनुः दक्षादयः प्रजाद्यक्षः नैष्ठिकाः सनकादयः मरीचिरत्र्यङ्गैरसौ पुलस्त्यः पुलः क्रतुः भृगुर्वसिष्ठः इत्येते मदन्ता ब्रह्मवादिनः अद्यापि वाचस्पतयस्तपो विद्यासमाधिभिः पश्यन्तोऽपि न पश्यन्ति पश्यन्तं परमेश्वरम् शब्दब्रह्मणि दुष्पारे चरन्त उरुविस्तरे मन्त्रलिङ्गैर्व्यवच्छिन्नं भजन्तो न विदुः परं सर्वेषामेव जन्तूनां सततं देहपोषणे अस्ति प्रज्ञा समायत्ता को विशेषस्तदा नृणाम् लब्ध्वेहान्ते मनुष्यत्वं हित्वा देहाद्य सद्ग्रहम् आत्मश्रत्या विहायेदं जीवात्मा स विशिष्यते यदा यमनुगृह्णाति भगवानात्मभावितः स जहाति मतिं लोके वेदे च परिनिष्ठिताम् तस्मात् कर्मसु वर्हिष्मन् न ज्ञानादर्थनाकाशिषु मार्थदृष्टिं कृथा श्रोत्रस्पर्शिष्व स्पृष्टवस्तुषु स्वं लोकं न विदुस्ते वै यत्र देवो जनार्दनः आहुर्धूम्रधियो वेदं शकर्मकमतद्विदः आस्तीर्यदर्वहि प्रागग्रही कार्सेन क्षितिमण्डलं स्तब्धो बृहद्वधान्मानि कर्मणा वैस्य यत्परं तत्कर्म हरितोषं यत् सा विद्या तन्मतिर्यत्या हरिर्देहभृतामात्मा स्वयं प्रकृतिरीश्वरः तत्पादमूलं शरणं यतः क्षेमो नृणामिह स वै प्रियतमश्चात्मा यतो न भयमण्वपि इति वेद स वै विद्वान् यो विद्वान् स गुरुर्हरिः। नारद उवाच प्रश्न एवं हि सच्छिन्नो भवतः पुरुषर्षभ अत्र मे वदतो गुह्यं निशामय सुनिश्चितम् क्षुद्रं चरं सुमनसां शरणे मिथित्वा रक्तं षडङ्घ्रिगणसामसुलुब्धकरणम् अग्रे ब्रकानश्रुतपो विगणय्ययान्तं पृष्ठे मृगं मृगयलुब्धकवाळभिन्नम् अस्यार्थः सुमनः समधर्माणां स्त्रीणां सरल आश्रमे पुष्पमधुगन्धवच्छुद्रतमं काम्यकर्म विपाकजं कामसुखलभं जेभ्योपस्थ्यादि
विचिन्वन्तं मिथुनीभूय तदविनिवेशितमनसम् षडङ्घ्रिगळसामगीत वदति मनोहर वनितादि जनालापे स्वतितरामति प्रलोभितकर्णमग्रे भृकयूथवदात्मन् आयुर्हरतो अहोरात्रान् तान् काललव विशेषान् विगणय्य गृहेषु विहरन्तम् पृष्ठत एव परोक्षमनुप्रवृत्तो लुब्धकः कृतान्तोऽन्तः सरेण यमिह परा विद्यति तमेममात्मानमहो राजन् भिन्नहृदयं द्रष्टुमर्हसि ते। स त्वं विचक्ष्य मृगचेष्टितमात्मनोऽन्तः चित्तं नियच्छ हृदि कर्णधुनीं च चित्ते जय्यङ्गनाश्रममसत्तमयूथगाथं प्रीडीहि हंसशरणं विरमक्रमेण। राजोवाच श्रुतमन्वीक्षितं ब्रह्मन् भगवान् यद्भाषत नैतज्जानन्त्युपाध्यायः किं न ब्रूयुर्विदुर्यदि संशयोऽत्र तु मे विप्र सच्छिन्नस्तत्कृतो महान् रसयोऽपि हि मुह्यन्ति यत्र नेन्द्रियवृत्तयः। कर्मण्यारभते येन पुमानिह विहायतम् अमूत्रान्येन देहेन जुष्टानि स यदश्नुते इति वेदविदां वादः श्रूयते तत्र तत्र कर्म यत् क्रियते प्रोक्तं परोक्षं न प्रकाशते। नारद उवाच येनैवारभते कर्म तेनैवामुत्र तत्पुमान् भुङ्क्ते यव्यवधानेन लिङ्गेन मनसा स्वयं शयानमिममुत्सृज्य स्वसन्तं पुरुषो यथा कर्मात्मन्याहितं भुङ्क्ते तादृशे नेतरेण वा। ममैते मनसा यद्यत् सावहम् इति ब्रुवन् गृहविळीयात् तत्पुमान् राद्धं कर्म येन पुनर्भवः यथानुमीयते चित्तम् उभयैरिन्द्रियैः तैः एवं प्राग्देहजं कर्म लक्ष्यते चित्तवृत्तिभिः। नानुभूतं क्व चानेन देहेना दृष्टमश्रुतं कदाचिदुपलभ्येत यद्रूपं यादृगात्मनि तेनास्य तादृशं राजन् लिङ्गिनो देहसम्भवं श्रद्धत्स्वाननुभूतोऽर्थो न मनः स्पृष्टुमर्हति। मन एव मनुष्यस्य पूर्वरूपाणि संसति भविष्यतश्च भद्रं ते तथैव न भविष्यतः अदृष्टमश्रुतं चात्र क्वचिन्मनसि दृश्यते यथा तथानुमन्तव्यं देशकालक्रियाश्रयम्। सर्वे क्रमानुरोधेन मनसीन्द्रियगोचरः आयान्ति वर्गसो यान्ति सर्वे समनसो जनः सत्त्वैकनिष्ठे मनसि भगवत्पार्श्ववर्तिनि तमश्चन्द्रमसि वेदम् उपरज्यावभासते। नाहं ममेति भावोऽयं पुरुषे व्यवधीयते
यावद्बुद्धिमनोच्छार्थ गुणव्यूहो यनादिमान् सुप्तिमूर्छोपतापेषु प्राणायन विघाततः नेहतेहमिति ज्ञानं मृत्यु प्रज्वारयोरपि गर्भे बाल्येऽप्यपौष्कल्या देकादशविधं तदा लिंगं न दृश्यते यूनं नः कुभ्यां चन्द्रमसो यथा अर्थेय विद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेन तथा गमो यथा एवं पंचविधं लिंगं त्रिवत्षोडश विस्तृतम् एष चेतनया युक्तो जीव इत्यभिधीयते अनेन पुरुषो देहान् उपादत्ते विमुञ्चति हर्षं शोकं भयं दुःखं सुखं चानेन विन्दति भक्ति कृष्णे दया जीवे स्वकुण्ठाज्ञानमात्मनि यदि स्यादात्मनो भूयाद् अपवर्गस्तु संसृतिः यथा तृणजलूकेयं नापयात्यपयाति च न त्यजेन्म्रियमाणोऽपि प्राग्देहाभिमतिं जनः यावदन्यं न विन्देत व्यवधानेन कर्मणां मन एव मनुष्येन्द्र भूतानां भवभावनं यदाच्छैश्चरितान् ध्यायन् कर्मण्याचिनुते सकृत् सति कर्मण्यविद्यायां बन्धः कर्मण्यनात्मनः अतस्तदपवादार्थं भज सर्वात्मना हरिं पश्यस्तदात्मकं विश्वं स्थित्युत्पत्त्यप्ययायतः मैत्रेय उवाच भागवतमुख्यो भगवान् नारदो हंसयोर्गतिं प्रदर्शय मुमामन्त्र्य सिद्धलोकं ततो गमात् प्राचीनबर्हिराजर्षि प्रजासर्गाभिरक्षणे आदिस्य पुत्रानगमत् तपसे कपिलाश्रमम् तत्रैकाग्रमना वीरो गोविन्दचरणाम्बुजं विमुक्तसङ्गोऽनुभजन् भक्त्या तत्साम्यतामगात् एतदध्यात्मपारोक्ष्यं गीतं देवर्षिणानघ यः श्रावयेद्यः शृणुयात् सलिङ्गेन विमुच्यते एतन्मुकुन्द यशसा भुवनं पुनानं देवर्षिवर्यमुखनिसृतमात्मशौचं यः कीर्त्यमानमधिगच्छति पारमेष्ठ्यं नास्मिन् भवे भ्रमति मुक्तसमस्तबन्धः अध्यात्मपारोक्ष्यमिदं मयाधिगतमद्भुतम् एवं स्त्रियाश्रमः पुंसश्छिन्नो मुत्र च संशयः। इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे प्राचीनबर्हिर्नारदसंवादो नामैकोनत्रिंशोत्सवः श्रीकृष्णार्पणमस्तु। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः।